अधुना अहं प्रोफेसर् वी कुटुम्बशास्त्री महोदयान् आह्वयामि। कृपया स्वविचारान् अत्र ते प्रस्तौतु। पुराणमित्येव न साधु सर्वं न चानवद्यं नवमित्यवद्यं सन्तः परीक्ष्यान्यतरद्भजन्ते मूढः परप्रत्ययनेय बुद्धिः। मंचस्योपरि विराजमानाः विद्वद्वरेण्याः सभायामुपस्थिताः सरस्वतीमूर्तयः बहुत्र विचारणीयं वर्तते। यदा खलु पाश्चात्यानां कालगणनानुसारमेव विश्वस्य प्राचीनतम वाङ्मयात्मके ऋग्वेदे स्पष्टमभिहितमस्ति आनो भद्राः कर्तवो यन्तु विश्वतः न तु भारततः न तु मम गृहतः परगृहतः विश्वतः। नाम अस्माकं दृष्टिः सार्वत्रिकी आसीत्। सर्वविध विचाराः सर्वेभ्यः कोणेभ्यः उत्तम विचाराः सन्ति। तान् स्वीकर्तुम् अत्र एषा सन्ततिः भारतीया सन्ततिः सर्वदा जागृता वर्तते। तत्रैव पूर्वपक्ष उत्तरपक्ष इति अंशद्वयम् अहम् आदौ राजीव मल्होत्रा महाभागान् हृदयेनाभिनन्दामि। एतादृशं ग्रन्थं लिखित्वा अस्माकम् उपकारं कृतवानिति। यत्र प्रप्रथमं न तु आङ्ग्लमाध्यमेन संस्कृताध्ययनं कृतवन्तः ये संस्कृतविद्वांसः तेषां मेथडालजी मध्ये अस्मदीय परंपरागत पदानां तथैव उपयोगः करणीयः इति अहं संघर्षमकरवं कोऽपि न श्रुतवान्। मां निन्दितवन्तः, परन्तु अद्य राजीव मल्होत्रा महोदयः तत्पक्षं स्वीकृत्य अस्माकं सपोर्ट् ददाति। यतो हि वयम् अन्यदीय सांस्कृतिक पदानि स्वीकृत्य वयं विचारं कुर्मः तर्हि वयं बहुदूरं गन्तुं न शक्नुमः। यतो हि तादृशानि पदानि सन्ति यानि धर्म इति शब्दः भवतु, सामान्यशब्दः प्रसाद इति शब्दः भवतु। कः भेदः अन्नस्य च प्रसादस्य च इदं विवरीतुं न शक्यते, अनूदितुं न शक्यते। प्रसादस्य पृष्ठभूमिर्भिन्ना, अन्नस्य पृष्ठभूमिर्भिन्ना। प्रसाददृष्ट्या अन्नस्वीकारस्य पृष्ठभूमिर्भिन्ना, सांस्कृतिक पृष्ठभूमिः भिन्ना। इदं सर्वम् अवगन्तव्यं। वयम् अन्नम् अन्नार्थं न खादितवन्तः। ईश्वर प्रसाद रूपेण अन्नं यदा खादामः तद् ऐश्वर्य संपत्त्या, ऐश्वरी संपत्तिः या दैवी संपत्तिः कथिता, तां संपत्तिं वयं प्राप्नुमः इति वयं जानीमः। बालादारभ्य वृद्धपर्यन्तं सर्वे वयं भारतीया जानीमः। परन्तु एतादृश विषयेषु दृष्टिः न दीयते विमर्शकैः। मम सौभाग्येन वा दौर्भाग्येन वा पाण्डिचेरी संस्कृत सेंट्रल यूनिवर्सिटी इत्यत्र मेन स्ट्रीम यूनिवर्सिटी मध्ये संस्कृत प्रोफेसर भूत्वा गतोऽहं बहु शिक्षितवान्। जीवने 10 वर्षाण्यासं 10 वर्षपर्यन्तम् एष एव सङ्ग्रामः मया अपि कृतो वर्तते। तत्र रिसर्च मेथडालजी अपूर्वं यद्वस्तु प्रथयति इति कथनवत् ते मां भाययन्ति स्म। किमसौ ब्रह्मपदार्थः यज्ञातुं न शक्यते तदाश्रित्य बहु विडम्बना भवति स्म। परन्तु यदा अहं तत् मेथडालजी पश्यामि, तत् मेथडालजी समग्रापि संस्कृताध्ययनार्थम् अनुपयुक्त एव आसीत्। तदा मम विभागे कथयामि, कोऽपि श्रोता न भवति। इतः सर्वे इतरे पूर्वपक्षसिद्धान्तपक्षीयाः आसन्। अतः पूर्वपक्षः सिद्धान्तः इति या परंपरा भारते प्रवृत्ता, सा परंपरा अत्यंत महती परंपरा। इदानीं समयावकाशः नास्ति, केवलम् एतदेव कथयामि। लुप्तानां श्रवणसम्प्रदाय ग्रन्थानां रिकन्स्ट्रक्शन्, आङ्ग्लशब्दम् उपयुञ्जे बुद्धिपूर्वकं पुनः सम्पादनं वयं कर्तुं शक्नुमः अस्मदीय वैदिकदर्शनेषु कृतपूर्वपक्षाणाम् आधारेण, यत् तिब्बत् संस्था कुर्वती वर्तते। इत्युक्ते तादृश प्रामाणिकया रीत्या वयम् इतरेषां मतम् अवगत्य वयं तस्य खण्डनमण्डनादिकं कृतवन्तः। क्वचिदपि प्रतारणादिकं नासीत्। परन्तु एवम् अद्य वक्तुं शक्नुमो वा? ज्ञानमस्माकं कियत् दूरं वर्तते? एकम् उदाहरणं कथयामि।
वेदवाङ्मयस्य विमर्शसन्दर्भे कदाचित् कर्मपरकव्याख्यानं शायणादीनाम् अप्रामाणिकमिति महान् कश्चन प्रवादः बहुकालतः प्रवर्तमानो वर्तते। परन्तु यजुर्वेदे प्रथमपङ्क्तौ ईशेत्वा इति मन्त्रस्य समनन्तरं तस्यैव मन्त्रस्य अवयवभूतब्राह्मणभागे ईशेत्वा इति मन्त्रे ईशेत्वोर्जेत्वा पायवस्थो पायवस्थदेवो वस्य पिता प्रार्पयतु श्रेष्ठतमाय कर्मणे इति वर्तते। श्रेष्ठतमाय कर्मणि, श्रेष्ठतमा इज ओनली ए सुपरलेटिव, कर्मणे किं कापि क्रियार्थं। किं तत् श्रेष्ठतमं कर्म? मम दृष्ट्या भोजनं श्रेष्ठतमं कर्म स्यात्, अन्यस्य दृष्ट्या विहरणं श्रेष्ठतमं कर्म स्यात्। किं कर्म इति वेदे नास्ति। तत्र ब्राह्मणं वदति यज्ञो वै श्रेष्ठतमं कर्म इति ब्राह्मणवाक्यं वर्तते। इदानीं वैज्ञानिकाः मेथडालजिस्ट्स् कथयन्ति ब्राह्मणग्रन्थाः अनन्तरकालीनाः, अतः तेषां प्रामाणिकता नास्ति। तर्हि कथमहं श्रेष्ठतमाय कर्मणे इत्यवगच्छामि? ओके, अनन्तरकालीनाः इति अहमप्यङ्गीकरोमि। तथापि वेदकालात् अचिरप्रवृत्तकाले ब्राह्मणानि कृतानि, न तु अद्य तु न कृतानि। तर्हि तावता वैदिकसम्प्रदायः अद्य दिनापेक्षया सुदृढस्तु वर्तते। तर्हि तस्य वचनस्य प्रामाण्यं नास्ति चेत् भवतः वचनस्य का प्रामाणिकता वर्तते? प्रष्टारः न सन्ति। बहवः एतादृशाः विषयाः अस्माकं सकाशे। यदि ब्राह्मणवाक्यमिदं स्वीक्रियते तर्हि सायणभाष्यं सिद्धम्। यतोहि एवं सर्वत्र ब्राह्मणवाक्यानि स्वीकृत्यैव ब्राह्मणं निरुक्तम् अन्यत् कति पूर्वमीमांसा दर्शनं सहस्रन्यायसंहितं पूर्वमीमांसा दर्शनं एतदाधारीकृत्य सायणभाष्यं प्रवर्तते। एतत्त्रयम् आधारीकृत्य कोऽपि विद्वान् सायणभाष्यं खण्डयतु, वयं तस्य अत्रैव उपावेश्य राज्याभिषेकं कुर्मः, साम्राज्यपट्टाभिषेकं कुर्मः। परन्तु एतत्त्रयं दूरीकृत्य भवन्तः एन्थ्रोपोलाजिकल् स्टडीस्, नो चेत् अन्यसंस्कृतो एवं वर्तते, अवस्था मध्ये एवमासीत्, तदर्थम् एतदत्र व्याख्यानं करोमि। का राजाज्ञा? अङ्गीकर्तव्यस्य का वा राजाज्ञा? यतोहि निरुक्तकालं स्वीकुर्वन्तु, ब्राह्मणकालं स्वीकुर्वन्तु, जैमिनिकालं स्वीकुर्वन्तु, सर्व प्राच्य पाश्चात्य विदुषाम् एकाभिप्रायेण कालं स्वीकुर्वन्तु। ते प्राचीनतमाः सन्ति। तेषां यत् वैदिकव्याख्यानपरम्परा विवरणं वर्तते तन्मार्गं नाहं तत्र नादरं दर्शयामि। अहं तु अन्यविधं मेथडालजि अप्लै करोमि। पृथग्विधं मेथडालजि अप्लै कुर्वन्ति चेत् सर्वत्र सर्वं साधयितुं शक्यते। कश्चित् महापुरुषः उपनिषदर्थानां केवलं गौः यत्र पानीयं पिबति एकपात्रविशेषः तदर्थपरतया उपनिषद्वाक्यानां विवरणं कृतवान्। कर्तुं शक्यते। भाषायाः परिवर्तनार्थं व्याख्यानार्थं सामर्थ्यमस्ति चेत् सर्वं कर्तुं शक्यते। अतः मेथडालजी विषये यः प्रश्नः राजीव मल्होत्रा महोदयैः उत्थापितः सः अत्यन्तं मौलिकः प्रश्नः। पूर्वपक्ष उत्तरपक्ष परंपरा विषये यः मौलिकः प्रश्नः उत्थापितः सः अत्यन्तं स्वागतीकर्तव्यः पक्षः। बहुवारं मल्होत्रा महोदयः स्पष्टं लिखितवान् अस्ति, योग्यविमर्शपूर्वकं यदि दोषदर्शनं क्रियते स्वागती करणीयमित्येव पक्षं स वदति। न तु अतएव अहमपि पूर्वमेव कथितवान्, इदं न राजीव मल्होत्रा महोदयेन कथितं, कालिदासेन कथितं। सहस्रद्वयवर्षेभ्यः पूर्वं पुराणमित्येव न साधु सर्वं, न चानवद्यं नवमित्यवद्यम् इति अस्ति अस्माकं परम्परा। तर्हि एषा परम्परा अवश्यमेव रक्षणीयं। विशिष्य वयं दर्शनव्याकरणादिविषयेषु बद्धादरा भवामः, परन्तु संस्कृतस्य वस्तुतः हानिः जायमाना वर्तते। वेद पुराण इतिहास स्मृतिग्रन्थ अध्ययनद्वारा। अहं किं वदामि, परन्तु दोषः सर्वात्मना कुत्रचित् न आरोपणीयः। यतोहि सांस्कृतिक पृष्ठभूमिर्भिन्ना। उत्तमं कार्यं तु सर्वे कुर्वन्ति इति अभिनन्दनीयाः सर्वे सन्ति, परन्तु तावता प्रमाणेन उत्तमतया अध्ययनं कृत्वा
ఏకైకः సంస్కృతజ్ఞः ఏకైకం విషయం స్వీకృత్య అథవా ఏకైకం గ్రంథం స్వీకృత్య అథవా ఏకైకం గ్రంథకర్తారం విశేషరూపేణ స్వీకృత్య యది సముచితతరం ప్రమాణ ప్రదర్శన పూర్వకం అపేక్షిత సమాధాన దానం తావత్ భారతీయైః పారంపరికైః అస్మాభిः కరణీయం వర్తతే ఇత్యేవ మల్హోత్రా మహోదయోపి వదతి వయమపి తదేవ ఉద్ఘాటయామः తత్రైవ శైథిల్యం వయం అనుభవంతः స్మः. ప్రాచీనకాలే ఉపేక్ష ఆసీత్. కారణం కిం? మమ గురవः తేషాం అక్షరజ్ఞానమపి అన్యవిషయకం నాసీత్, కేవలం అద్వైతశాస్త్రజ్ఞానం ఆసీత్. ते प्रगल्भाः नासन्, परन्तु इदानीं सा स्थितिर्नास्ति. प्रायः वयम् आङ्ग्लं जानीमः, प्रायः वयं कंप्यूटर् द्वारा व्यवहारादिकं कर्तुं प्रभवामः. अस्माकं शक्तिः प्रतिभा च द्विगुणिता वर्तते. यद्यपि शास्त्रीय बलं किञ्चित् न्यूनतां गतं, चिन्ता नास्ति, तदपि नास्तीति न. तर्हि अस्माकं स्कन्धेषु अद्य महान् भारो वर्तते यत् एकैकः संस्कृतज्ञः यथा राजीव मल्होत्रा महोदयः एकं सुनिश्चितम् एकम् अंशं स्वीकृत्य विचारविमर्शं करोति, तद्वत् वयं प्रत्येकमपि संस्कृतजनः एकैक संस्कृत विमर्शात्मकग्रन्थं स्वीकृत्य पूर्वोत्तरपक्षप्रदर्शनपूर्वकं सप्रमाणिकम् उत्तरम् अवश्यं यावत्पर्यन्तं न दद्मः तावत्पर्यन्तं एषः अस्मिन् सङ्ग्रामे पूर्वपक्षीयाणां विजयः उत्तरपक्षीयाणाम् अपजयश्च निश्चितो वर्तते. अतः अस्माभिर्जागरूकैर्भाव्यम्, अस्माभिः प्रतिवचनदातृभिर्भवितव्यं. पूर्वम् अस्माकं परम्परा आसीत् न्यायामृतग्रन्थः, इदानीमपि अद्वैतिभिः अधिकं सम्मान्यते मध्वाचार्यसम्प्रदायसिद्धजनापेक्षया. यतोहि तेषां प्रसादात् अद्वैतसिद्धिरुत्पन्ना. एवम् अस्माकं दृष्टिरस्ति. एवम् मम गुरवः साक्षात् माम् अवोचन्, यदि व्यासतीर्थाः न आसन् तर्हि मधुसूदनसरस्वती न अभविष्यत्. तर्हि एतादृश वादविवादपरम्परा वर्धताम् अभिवर्धतां. भूयो भूयोपि राजीव मल्होत्रा महोदय सकाशात् एतादृशग्रन्थपरम्परा प्रवर्तताम्. एवं सर्वानपि विनिवेद्य आकाङ्क्ष्य पुनरपि एकवारं राजीव मल्होत्रा महोदयं हृदयेनाभिनन्द्य विरमामि. धन्यवादाः.